ಹಸ್ತೆ ಧವಲತರಾಂ ಶುಕಗಂಧಮಾಲ್ಯಶೋಭೆ ಭಗವತಿ ಹರಿವಲ್ಲಭೆ ಮನೋಜ್ಞೆ ತ್ರಿಭುವನ ಭೂತಿಕರಿ ಪ್ರಸೀದ ಮಹ್ಯಂ. ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರದಲ್ಲಿ ಅಮ್ಮನವರಿಗೆ ಅರ್ಚಕ ವರೇಣ್ಯರು ಭಕ್ತರ ಪರವಾಗಿ ನಡೆಸಿಕೊಡುವಂತಹ ಕಾರ್ಯಕ್ರಮ ಇದಾಗಿದೆ. ಇಂತಹ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ದೇಶದ ನಾನಾ ಮೂಲೆಗಳಿಂದ ಬಂದ ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಒಗ್ಗೂಡಿ ತಾಯಿಯ ಸೇವೆಯಲ್ಲಿ ತಮ್ಮನ್ನು ತಾವು ತೊಡಗಿಸಿಕೊಂಡು ಧನ್ಯರಾಗುವಂತಹ ಒಂದು ಸುವರ್ಣಾವಕಾಶ. ಇಂತಹ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆದರದ ಸ್ವಾಗತ, ಸುಸ್ವಾಗತ. ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮವನ್ನು ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ಬಂದ ಭಕ್ತರಿಂದ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿದ ನಂತರ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮವೇ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅಥವಾ ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಎಂಬುದಾಗಿ ಕರೆಸಿಕೊಳ್ಳಲ್ಪಡುತ್ತದೆ. ಇಂತಹ ಕಾರ್ಯಕ್ರಮದ ಆರಂಭದಲ್ಲಿಯೇ ನಿರ್ವಿಘ್ನವಾಗಿ ಪರಿಸಮಾಪ್ತಿಯಾಗಬೇಕು ಅನ್ನುವಂತಹ ಉದ್ದೇಶದಿಂದ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆಯನ್ನು ಆರಂಭಿಸಿರುವಂತಹದ್ದು. ಅದಾದ ನಂತರ ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ ಇರುತ್ತದೆ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ಟುತ್ತಾರೆ. ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವನ್ನು ಶಾಸ್ತ್ರೋಕ್ತವಾಗಿ ನಡೆಸಿಕೊಡುತ್ತಾರೆ. ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ತೆಂಗಿನಕಾಯನ್ನೇರಿಸಿ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸೋಣ. ಯೇನ ದೇವಾಃ ಪವಿತ್ರೇಣ ಆತ್ಮಾನಂ ಪುಡತೆ ಸದಾ ತೇನ ಸಹಸ್ರಧಾರೇಣ ಪಾವಮಾನ್ಯಃ ಪುನಂತು ಮಾ ಪ್ರಾಜಾಪತ್ಯಂ ಪವಿತ್ರಂ ಶತೋದ್ಯಾಮಗಂ ಹಿರಣ್ಮಯಂ ತೇನ ಬ್ರಹ್ಮವಿದೋ ವಯಂ ಭೂತಂ ಬ್ರಹ್ಮ ಪುಣೀಮಹೇ ಇಂದ್ರಃ ಸುನೀತಿ ಸಹಮಾ ಪುನಾತು ಸೋಮಃ ಸ್ವಸ್ತ್ಯಾ ವರುಣಃ ಸಮೀಚ್ಯ ಯಮೋ ರಾಜಾ ಪ್ರಮೃಣಾಭಿಃ ಪುನಾತು ಮಾ ಜಾತವೇದಾಮೋರ್ಜಯಂತ್ಯಾ ಪುನಾತು ಭೂರ್ಭುವಃ ಸುವಃ ತಚ್ಛಂಯೋರಾವೃಣೀಮಹೇ ಗಾತುಂ ಯಜ್ಞಾಯ ಗಾತುಂ ಯಜ್ಞಪತಯೇ ದೈವೀ ಸ್ವಸ್ತಿರಸ್ತು ನಃ ಸ್ವಸ್ತಿರ್ಮಾನುಷೇಭ್ಯಃ ಊರ್ಧ್ವಂಜಿಗಾತು ಭೇಷಜಂ ಶನ್ನೋ ಅಸ್ತು ದ್ವಿಪದೇ ಶಂಚತುಷ್ಪದೇ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. उपदधातीत्युपादधाति तस्मात् सर्पान् ऋतून् अन्विति वायुः एति वरीवर्ति वृष्टिसनीरिति वृष्टिसनीः उपेति दधाति वृष्टिम् एव अवेति रुन्धे यत् एकधेत्येकाधा उपदध्यादित्युपदध्यात् एकं ऋतुं परिषेत् अनुपरिहारमित्यनुपरिहारं साधयति तस्मात् सर्वान् ऋतून् परिषति. यत् प्राणभृत इति प्राणभृतः उपधायेत्युपाधाय वृष्टिसनीरिति वृष्टिसनीः उपदधातीत्युपादधाति तस्मात् वायुप्रच्युतेति वायुप्रच्युत आदिवः वृष्टिः ईयते. पशवः वै खलु वै पशवः नाना अव्रता इति नाना अव्रताः ते अपः एव अभीति समनस इति स मनसः. यं कामयेत अपशुः स्यात् इति वयस्य आह तस्य उपधायेत्युपाधाय अपस्य आह उपेति दध्यात् असं ज्ञानमित्यसं ज्ञानम् एव अस्मै पशुभिरिति पशुभिः करोति अपशुः एव भवति. यं कामयेत पशुमानिति पशुमान् स्यात् इति अपस्य आह तस्य उपधायेत्युपाधाय वयस्य आह उपेति दध्यात् संज्ञानमिति संज्ञानम् एव अस्मै पशुभिरिति पशुभिः करोति पशुमानिति पशुमान् एव भवति.
चतस्रः पुरस्तात् उपेति दधाति तस्मात् चत्वारः रूपाणि द्वे इति शुक्ले इति द्वे इति कृष्णे इति मूर्धन्वतीरिति मूर्धन्वतीः भवन्ति तस्मात् पुरस्तात् मूर्धा पञ्चा दक्षिणायां श्रोण्याम् उपेति दधाति पञ्चा उत्तरस्यामित्युत्तरस्यां तस्मात् पश्चात् वर्षीयान् पुरस्तात् प्रवण इति पुरस्तात् प्रवणः पशुः बस्तः वयः इति दक्षिणे अगंसे उपेति दधाति वृष्णिः वयः इति उत्तर इत्युत्तरे अगंसौ एव प्रतीति दधाति व्याघ्रः वयः इति दक्षिणे पक्षे उपेति दधाति सिंहः वयः इति उत्तर इत्युत्तरे पक्षयोः एव वीर्यं दधाति पुरुषः वयः इति मध्ये तस्मात् पुरुषः पशूनाम् अधिपतिरित्यधिपतिः इंद्र अग्नि इति इंद्र अग्नि अव्यथमानाम् इति स्वयमातृणामिति स्वयम् आतृणाम् उपेति दधाति इंद्राग्निभ्यामिति इंद्राग्निभ्याम् वै इमौ लोकौ विधृताविति विधृतौ अनयोः लोकयोः विधृत्या इति विधृत्यै अधृता इव वै एषा यत् मध्यमा क्षितिः अन्तरिक्षम् इव वै एषा इंद्र अग्नि इति इंद्र अग्नि इति आह इंद्राग्नि इति इंद्र अग्नि वै देवानाम् ओजो भृता वित्योजः भृतौ ओजसा एव एनाम् अन्तरिक्षे चिनुते धृत्यै स्वयमातृणामिति स्वयम् आतृणाम् उपेति दधाति अन्तरिक्षं वै स्वयमातृण्येति स्वयम् आतृण्णा अन्तरिक्षम् एव उपेति धत्ते अश्वम् उपेति घ्रापयति प्राणमिति प्राणम् एव अस्याम् दधाति अथो इति प्राजापत्य इति प्राजापत्यः वै अश्वः प्रजापतिनेति प्रजापतिना एव अग्निम् छिनुते स्वयमातृण्येति स्वयम् आतृण्णा भवति प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत्सृष्ट्यै अथो इति सुवर्गस्येति सुवहागस्य लोकस्य अनुख्यात्या इत्यनुख्यात्यै देवानाम् वै सुवर्गमिति सुवहागम् लोकम् यताम् दिशः समिति अव्लीयन्ता ते एताः दिश्याः अपश्यन् ताः उपेति अदधता ताभिः वै ते दिशः अदृगम्हन् यत् दिश्याः उपदधातीत्युपदधाति दिशाम् विधृत्या इति विधृत्यै दश प्राणभृत इति प्राणभृतः पुरस्तात् उपेति दधाति न वा वै पुरुषे प्राणा इति प्राणाः नाभिः दशमी प्राणानिति प्राणान् एव पुरस्तात् धत्ते तस्मात् पुरस्तात् प्राणा इति प्राणाः ज्योतिष्मतीम् उत्तमामित्युत्तमाम् उपेति दधाति तस्मात् प्राणानामिति प्राणानाम् वाक् ज्योतिः उत्तमेत्युत्तमा दशा उपेति दधाति दशा अक्षरेति दशा अक्षरा विराडिति विराट् विराडिति विराट् छन्दसा ज्योतिः ज्योतिः एव पुरस्तात् धत्ते तस्मात् पुरस्तात् ज्योतिः उपेति आस्महे छन्दागंसि पशुषु आजिम् अयुहूतान् बृहति उदिति अजयत् तस्मात् बार्हताः पशवः उच्यन्ते एमा छन्दः इति दक्षिणतः उपेति दधाति तस्मात् दक्षिणावृत इति दक्षिणा आवृतः मासाः पृथिवी छन्दः इति पश्चात् प्रतिष्ठित्या इति प्रतिस्थित्यै अग्निः देवता इति उत्तरत इत्युत्तरतः ओजः वै अग्निः ओजः एव उत्तरत इत्युत्तरतः धत्ते तस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति षट्त्रिगंशदिति षट्त्रिगंशत् समिति पद्यन्ते षट्त्रिगंशदक्षरेति षट्त्रिगंशत् अक्षर बृहति बार्हताः पशवः बृहत्या एव अस्मै पशून् अवेति रुन्धे बृहति छन्दसाम्
स्वराज्यमिति स्वराज्यं परीति इयाया यस्य एताः उपधीयन्त इत्युपाधीयन्ते गच्छति स्वराज्यमिति स्वराज्यं सप्ताबालखिल्या इति बालाखिल्याः पुरस्तात् उपेति दधाति सप्ता पश्चात् सप्ता वै शीर्षण्याः प्राणा इति प्राणाः द्वौ अवा अंचौ प्राणानामिति प्राणानां सवीर्यत्वायेति सवीर्यात्वाय मूर्धा असीराट् इति पुरस्तात् उपेति दधाति यन्त्रीराट् इति पश्चात् प्राणानिति प्राणान् एव अस्मै समीचः दधाति देवाः वै यत् यज्ञे अकुर्वत तत् असुराः अकुर्वत ते देवाः एताः अक्ष्णया स्तोमीया इत्यक्ष्णया स्तोमीयाः अपश्यन् ताः अन्यथा अनूच्येत्यनूच्य अन्यथा उपेति अदधत तत् असुराः न अन्वपायन्नित्यनो अवायन् ततः देवाः अभवन् परेति असुराः यत् अक्ष्णया स्तोमीया इत्यक्ष्णया स्तोमीयाः अन्यथा अनूच्येत्यनूच्य अन्यथा उपदधातीत्युपदधाति भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै भवति आत्मना अपरेति अस्या भ्रातृव्यः भवति आशुः त्रिवृतिति त्रिवृत इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञमुखं वै त्रिवृतिति त्रिवृत यज्ञमुखमिति यज्ञमुखम् एव पुरस्तात् वीति यातयति व्योमेति व्योमा सप्तदश इति सप्तादशः इति दक्षिणतः अन्नं वै व्योमेति व्योमा अन्नं सप्तदश इति सप्तादशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते धरुणः एकविंश इत्येकविंशः इति पश्चात् प्रतिष्ठेति प्रतिष्ठा वै एकविंश इत्येकविंशः प्रतिष्ठित्या इति प्रतिष्ठित्यै भान्तः पञ्चदश इति पञ्चादशः इति उत्तरत इत्युत्तरतः ओजः वै भान्तः ओजः पञ्चदश इति पञ्चादशः ओजः एव उत्तरत इत्युत्तरतः धत्ते एतस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति प्रतूर्तिरिति प्रतूर्तिः अष्टादश इत्यष्टादशः इति पुरस्तात् उपेति दधाति द्वौ त्रिवृताविति त्रिवृतौ अभिपूर्वमित्यभिपूर्वं यज्ञमुख इति यज्ञमुखे वीति यातयति अभिवर्त इत्यभिवर्तः सविगुंश इति सविगुंशः इति दक्षिणतः अन्नं वै अभिवर्त इत्यभिवर्तः अन्नं सविगुंश इति सविगुंशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते वर्चः द्वाविगुंशः इति पश्चात् यत् विगुंशतिः द्वे इति तेन विराजाविति विराजौ यत् द्वे इति प्रतिष्ठेति प्रतिष्ठा तेन विराजोरिति विराजो ओहो एव अभिपूर्वमित्यभिपूर्वम् अन्नाद्य इत्यन्न अद्य प्रतीति तिष्ठति तपः नवदश इति नवदशः इति उत्तरत इत्युत्तरतः तस्मात् सव्यः हस्तयोः तपस्वितर इति तपस्वीतरः योनिः चतुर्विगुंश इति चतुर्विगुंशः इति पुरस्तात् उपेति दधाति चतुर्विगुंशत्यक्षरेति चतुर्विगुंशति अक्षरा गायत्री गायत्री यज्ञमुखमिति यज्ञमुखम् यज्ञमुखमिति यज्ञमुखम् एव पुरस्तात् वीति यातयति गर्भाः पञ्चविगुंश इति पञ्चविगुंशः इति दक्षिणतः अन्नं वै गर्भाः अन्नं पञ्चविगुंश इति पञ्चविगुंशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते ओजः त्रिनव इति त्रिनवः इति पश्चात् इमे वै लोकाः त्रिनव इति त्रिनवः एषु एव लोकेषु प्रतीति तिष्ठति सम्भरण इति सम्भरणः त्रयो विगुंश इति त्रयः विगुंशः इति उत्तरत इत्युत्तरतः तस्मात् सव्यः हस्तयोः सम्भार्यतर इति सम्भार्यतरः कर्तुः
एकत्रिगुंश इत्येका त्रिगुंशः इति पुरस्तात् उपेति दधाति वाक् वै कर्तुः यज्ञमुखमिति यज्ञामुखं वाक् यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति वर्धस्याविष्टपं चतुस्त्रिगुंश इति चतुः त्रिगुंशः इति दक्षिणतः असौ वै आदित्यः वर्धस्याविष्टपं ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव दक्षिणतः धत्ते एतस्मात् दक्षिणः अर्धः ब्रह्मवर्चसितर इति ब्रह्मवर्चसीतरः प्रतिष्ठेति प्रतिष्ठा त्रयस्त्रिगुंश इति त्रयः त्रिगुंशः इति पश्चात् प्रतिष्ठित्या इति प्रतिष्ठित्यै एनाकः षट्त्रिगुंश इति षट् त्रिगुंशः इति उत्तरत इत्युत्तरतः सुवर्ग इति सुवहागः वै लोकः नाकः सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्या इति समष्ट्यै अग्नेः भागः असि इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखं वै अग्निः यज्ञमुखमिति यज्ञामुखं दीक्षा यज्ञमुखमिति यज्ञामुखं ब्रह्मा यज्ञमुखमिति यज्ञामुखं त्रिवृदिति त्रिवृत् यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयते नृचक्षसामिति नृचक्षसां भागः असि इति दक्षिणतः शुश्रुवागुंसः वै नृचक्षस इति नृचक्षसः अन्नं धाता जाताय एव अस्मै अन्नम् अपीति दधाति तस्मात् जातः अन्नम् अस्ति जनित्रं स्मृतं सप्तदश इति सप्तादशः स्तोमः इति आह अन्नं वै जनित्रम् अन्नं सप्तदश इति सप्तादशः अन्नम् एव दक्षिणतः धत्ते एतस्मात् दक्षिणेन अन्नम् अद्यते मित्रस्य भागः असि इति पश्चात् प्राण इति प्राणः वै मित्रः अपान इत्यपानः वरुणः प्राणापानाविति प्राण अपानौ एव अस्मिन् दधाति दिवः वृष्टिः वाताः स्मृताः एकविगुंश इत्येका विगुंशः स्तोमः इति आह प्रतिष्ठेति प्रतिष्ठा वै एकविगुंश इत्येका विगुंशः प्रतिष्ठित्या इति प्रतिष्ठित्यै इन्द्रस्य भागः असि इति उत्तरत इत्युत्तरतः ओजः वै इन्द्रः ओजः विष्णुः ओजः क्षत्रम् ओजः पञ्चदश इति पञ्चादशः ओजः एव उत्तरत इत्युत्तरतः धत्ते तस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति वसूनां भागः असि इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखं वै वसवः यज्ञमुखमिति यज्ञामुखं रुद्राः यज्ञमुखमिति यज्ञामुखं चतुर्विगुंश इति चतुः विगुंशः यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति आदित्यानां भागः असि इति दक्षिणतः अन्नं वै आदित्याः अन्नं मरुतः अन्नं गर्भाः अन्नं पञ्चविगुंश इति पञ्चविगुंशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते अदित्यै भागः असि इति पश्चात् प्रतिष्ठेति प्रतिष्ठा वै अदितिः प्रतिष्ठेति प्रतिष्ठा पूषा प्रतिष्ठेति प्रतिष्ठा त्रिनव इति त्रिनवः प्रतिष्ठित्या इति प्रतिष्ठित्यै देवस्य सवितुः भागः असि इति उत्तरत इत्युत्तरतः ब्रह्मा वै देवः सविता ब्रह्मा बृहस्पतिः ब्रह्मा चतुष्टोम इति चतुः स्तोमः ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव उत्तरत इत्युत्तरतः धत्ते तस्मात् उत्तर इत्युत्तरः अर्धः ब्रह्मवर्चसितर इति ब्रह्मवर्चसीतरः सावित्रवतीति सावित्रवती भवति प्रसूत्या इति प्रसूत्यै तस्मात् ब्राह्मणानाम् उदीची सनिः प्रसूतेति प्रसूत आधर्त्रः चतुष्टोम इति चतुः स्तोमः इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखं वै धर्त्रः यज्ञमुखमिति यज्ञामुखं चतुष्टोम इति चतुः स्तोमः यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति यावानां भागः असि इति दक्षिणतः मासा आह वै यावा आह अर्धमासा इत्यर्धमासाः
अयावाह तस्मात् दक्षिणावृत इति दक्षिणा आवृतः मासा आह अन्नं वै यावा आह अन्नं प्रजा इति प्राजाः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते ऋभूणां भागः असि इति पश्चात् प्रतिष्ठित्य इति प्रतिस्थित्यै विवर्त इति विवर्तः अष्टाचत्वारिगुंश इत्यष्टाचत्वारिगुंशः इति उत्तरत इत्युत तरतः अनयोः लोकयोः सवीर्यत्वायेति सवीर्यात्वाया तस्मात् इमौ लोकौ समावद्वीर्याविति समावत् वीर्यौ यस्या मुख्यवतीरिति मुख्यावतीः पुरस्तात् उपधीयन्त इत्युपाधीयन्ते मुख्यः एव भवति यस्या अन्नवतीरित्यन्नवतीः दक्षिणतः अत्ति अन्नम् एति अस्या अन्नाद इत्यन्न अधः जायते यस्या प्रतिष्ठावतीरिति प्रतिष्ठावतीः पश्चात् प्रतीति एव तिष्ठति यस्या ओजस्वतीः उत्तरत इत्युत तरतः ओजस्वी एव भवति एति अस्या ओजस्वी जायते अर्कः वै एषः यत् अग्निः तस्य एतत् एव स्तोत्रम् एतत् शस्त्रं यत् एषा विधेति विधा यस्या मुख्यवतीरिति मुख्यावतीः पुरस्तात् उपधीयन्त इत्युपाधीयन्ते मुख्यः एव भवति एति अस्या मुख्यः जायते यस्या अन्नवतीरित्यन्नवतीः दक्षिणतः अत्ति अन्नम् एति अस्या अन्नाद इत्यन्न अधः जायते यस्या प्रतिष्ठावतीरिति प्रतिष्ठावतीः पश्चात् प्रतीति एव तिष्ठति यस्या ओजस्वतीः उत्तरत इत्युत तरतः ओजस्वी एव भवति एति अस्या ओजस्वी जायते अर्कः वै एषः यत् अग्निः तस्य एतत् एव स्तोत्रम् एतत् शस्त्रं यत् एषा विधेति विधा विधीयत इति विधीयते अर्के एव तत् अर्क्यम् अनुवीति धीयते अत्ति अन्नम् एति अस्या अन्नाद इत्यन्न अधः जायते यस्या एषा विधेति विधा विधीयत इति विधीयते यः उ च एनाम् एवं वेदा सृष्टिः उपेति दधाति यथा सृष्टमिति यथा सृष्टम् एव अवेति रुन्धे न वै इदं दिवा नानक्तम् आसीत् अव्यावृत्तमित्यपि आवृत्तं ते देवाः एताः व्युष्टिरिति वि उष्टिः अपश्यन् ताः उपेति अदधता ताभिः वै ते सुवर्गमिति सुवहागं लोकम् आयन् ताः उपेति अदधता ततः वै इदं वीति औच्छत् यस्या एताः उपधीयन्त इत्युपाधीयन्ते वीति एव अस्मै उच्छति अथो इति तमः एव अपेति हते अग्ने जातान् प्रेति नुदानः सपत्नान् इति पुरस्तात् उपेति दधाति जातान् एव भ्रातृव्यान् प्रेति नुदते सहसा जातान् इति पश्चात् जनिष्यमाणान् एव प्रतीति नुदते चतुश्चत्वारिगुंश इति चतुः चत्वारिगुंशः स्तोमः इति दक्षिणतः ब्रह्मवर्चसमिति ब्रह्मवर्चसं वै चतुश्चत्वारिगुंश इति चतुः चत्वारिगुंशः ब्रह्मवर्चसमिति ब्रह्मवर्चसम् एव दक्षिणतः धत्ते तस्मात् दक्षिणः अर्धः ब्रह्मवर्चसितर इति ब्रह्मवर्चसीतरः षोडशः स्तोमः इति उत्तरत इत्युत तरतः ओजः वै षोडशः ओजः एव उत्तरत इत्युत तरतः धत्ते तस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति वज्रः वै चतुश्चत्वारिगुंश इति चतुः चत्वारिगुंशः वज्रः षोडशः यत् एते इति इष्टके इति उपदधातीत्युपदधाति जातान् च एव जनिष्यमानान् च भ्रातृव्यान् प्रणुद्येति प्रानुद्या वज्रम् अनुप्रेति हरति स्तृत्यै पुरीशवतीमिति पुरीशावतीं मध्ये उपेति दधाति पुरीशं
वै मध्यम् आत्मनः सात्मानमिति सा आत्मानम् एव अग्निं छिनुते सात्मेति सा आत्मा अमुष्मिन् लोके भवति यः एवं वेद एताः वै असपत्नाः नाम इष्टकाः यस्या एताः उपधीयन्त इत्युपाधीयन्ते एन अस्या सपत्नः भवति पशुः वै एषः यत् अग्निः विराज इति वीराजः उत्तमायामित्युत तमायां चित्याम् उपेति दधाति विराजमिति वीराजम् एव उत्तमामित्युत तमां पशुषु दधाति तस्मात् पशुमानिति पशुमान् उत्तमामित्युत तमां वाचं वदति दश दशेति दश दश उपेति दधाति सवीर्यत्वायेति सवीर्या त्वाया अक्ष्णया उपेति दधाति तस्मात् अक्ष्णया पशवः अङ्गानि प्रेति हरन्ति प्रतिष्ठित्या इति प्रतिस्थित्यै यानि वै छन्दागंसि सुवर्ग्यानीति सुवहाग्यानि आसन् तैः देवाः सुवर्गमिति सुवहागं लोकम् आयन् तेन ऋषयः अश्राम्यन् ते तपः अतप्यन्त तानि तपसा अपश्यन् तेभ्यः एताः इष्टकाः निरिति अमिमता एवः छन्दः वरिवः छन्दः इति ताः उपेति अदधता ताभिः वै ते सुवर्गमिति सुवहागं लोकम् आयन् यत् एताः इष्टकाः उपदधातीत्युपदधाति यानि एव छन्दागंसि सुवर्ग्यानीति सुवहाग्यानि तैः एव यजमानः सुवर्गमिति सुवहागं लोकम् एति यज्ञेन वै प्रजापतिरिति प्रजापतिः प्रजा इति प्राजाः असृजत ताः स्तोमभागैरिति स्तोमभागैः एव असृजत यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति प्रजा इति प्राजाः एव तत् यजमानः सृजते बृहस्पतिः वै एतत् यज्ञस्य तेजः समिति अभरत् यत् स्तोमभागा इति स्तोमभागाः यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति स तेजसमिति सा तेजसम् एव अग्निं छिनुते बृहस्पतिः वै एतां यज्ञस्य प्रतिष्ठामिति प्रतिष्ठाम् अपश्यत् यत् स्तोमभागा इति स्तोमभागाः यत् स्तोमभागा इति स्तोमभागाः उपदधातीत्युपदधाति यज्ञस्य प्रतिष्ठित्या इति प्रतिस्थित्यै सप्त सप्तेति सप्त सप्त उपेति दधाति सवीर्यत्वायेति सवीर्या त्वाया तिस्रः मध्ये प्रतिष्ठित्या इति प्रतिस्थित्यै रश्मिः इति एव आदित्यम् असृजत प्रेतिरिति प्र इति धर्मम् अन्वितिरित्यनु इति दिवम् सन्धिरिति सन्धिः इति अन्तरिक्षं प्रतिधिरिति प्रतिधिः इति पृथिवीं विष्टम्भ इति विस्तम्भः इति वृष्टिं प्रवेति प्रावा इति अहः अनुवेत्यनुवा इति रात्रिम् उषिक इति वसून् प्रकेत इति प्राकेतः इति रुद्रान् सुदीतिरिति सुदीतिः इति आदित्यान् ओजः इति पितॄन् तन्तुः इति प्रजा इति प्राजाः प्रतनाशात् इति पशून् रेपत् इति ओषधीः अभिजिजित्यभिजित् असि युक्तग्रावेति युक्ता ग्रावा इन्द्राय त्वा इन्द्रं जिन्वा इति एव दक्षिणतः वज्रं परीति औहत् अभिजित्या इत्यभिजित्य ईताः प्रजा इति प्राजाः अपप्राणा इत्यपप्राणाः असृजत तासु अधिपतिरित्यधिपतिः असि इति एव प्राणमिति प्राणम् अदधात् यन्ता इति अपानमित्यपानं संसत्प इति संसत्पः इति चक्षुः वयोधा इति वयधाः इति श्रोत्रम् ताः प्रजा इति प्राजाः प्राणतीरिति प्राणतीः अपानतीरित्यपानतीः पश्यन्तीः शृण्वतीः न मिथुनी अभवन् तासु त्रिवृतिति त्रिवृत असि इति एव मिथुनम् अदधात् ताः प्रजा इति प्राजाः मिथुनी भवन्तीः न प्रेति अजायन्त ताः सगम्रोह इति संरोहः असि नीरोह इति निहिरोहः असि इति एव प्रेति अजनयत् ताः प्रजा इति प्राजाः प्रजाता इति प्राजाताः न प्रतीति अतिष्ठन्
ताः वसुकः असि वेषष्टिरिति वेषाष्टिः असि वस्यष्टिः असि इति एव येषु लोकेषु प्रतीति अस्थापयत् यत् आह वसुकः असि वेषष्टिरिति वेषाष्टिः असि वस्यष्टिः असि इति प्रजा इति प्राजाः एव प्रजाता इति प्राजाताः येषु लोकेषु प्रतीति स्थापयति सात्मेति सा आत्मा अंतरिक्षं रोहति स प्राण इति सा प्राणः अमुष्मिन् लोके प्रतीति तिष्ठति अव्यर्धुक इत्यवि अर्धुकः प्राणापानाभ्यामिति प्राण अपानाभ्यां भवति यः एवं वेद नाकसद्भिरिति नाकसद्भिः वै देवाः सुवर्गमिति सुवहागं लोकम् आयन् तत् नाकसदामिति नाकासदां नाकसत्वमिति नाकसत् त्वं यत् नाकसद इति नाकासदः उपदधातीत्युपादधाति नाकसद्भिरिति नाकसद्भिः एव तत् यजमानः सुवर्गमिति सुवहागं लोकम् एति सुवर्ग इति सुवहागः वै लोकः नाकः यस्य एताः उपधीयन्त इत्युपाधीयन्ते एना अस्मै अकं भवति यजमानायतनमिति यजमान आयतनं वै नाकसद इति नाकासदः यत् नाकसद इति नाकासदः उपदधातीत्युपादधाति आयतनमित्या आयतनम् एव तत् यजमानः कुरुते पृष्ठानां वै एतत् तेजः संभृतमिति संभृतं यत् नाकसद इति नाकासदः यत् नाकसद इति नाकासदः उपदधातीत्युपादधाति पृष्ठानाम् एव तेजः अवेति रुन्धे पञ्चचोडा इति पञ्चाचोडाः उपेति दधाति अप्सरसः एव एनम् एताः भूताः अमुष्मिन् लोके उपेति शेरे अथो इति तनूपाणीरिति तनूपाणीः एव एताः यजमानस्यायं द्विष्यात् तम् उपदधदित्युपादधत् ध्यायेत् एताभ्यः एव एनम् देवताभ्यः एति वृष्यति उत्तर इत्युत्तराः नाकसद्भ्य इति नाकसद्भ्यः उपेति दधाति यथा आजायाम् आनीयेत्य आनीय गृहेषु निषादयतीति निषादयति तादृक् एव तत् उपदधातीत्युपादधाति पृष्ठानाम् एव तेजः अवेति रुन्धे पञ्चचोडा इति पञ्चाचोडाः उपेति दधाति अप्सरसः एव एनम् एताः भूताः अमुष्मिन् लोके उपेति शेरे अथो इति तनूपानीरिति तनूपानीः एव एताः यजमानस्यायं विष्यात् तम् उपदधदित्युपादधत् ध्यायेत् एताभ्यः एव एनम् देवताभ्यः एति वृष्यति ताजक आर्तिम् एति ऋच्छति उत्तरा इत्युत्तराः नाकसद्भ्य इति नाकसद्भ्यः उपेति दधाति यथा आजायाम् आनीयेत्य आनीय गृहेषु निषादयतीति निषादयति तादृक् एव तत् पश्चात् प्राचीम् उत्तमामित्युत्तमाम् उपेति दधाति तस्मात् पश्चात् प्राची पत्नी अन्विति आस्ते स्वयमातृन्नामिति स्वयम् आतृन्नां च विकर्णीमिति विकर्णीं च उत्तमे इत्युत्तमे उपेति दधाति प्राण इति प्राणः वै स्वयमातृन्नेति स्वयम् आतृन्ना आयुः विकर्णीति विकर्णी प्राणमिति प्राणं च एव आयुः च प्राणानामिति प्राणानाम् उत्तमावित्युत्तमौ धत्ते तस्मात् प्राण इति प्राणः च आयुः च प्राणानामिति प्राणानाम् उत्तमावित्युत्तमौ न अन्याम् उत्तरामित्युत्तराम् इष्टकाम् उपेति दध्यात् यत् अन्याम् उत्तरामित्युत्तराम् इष्टकाम् उपदध्यादित्युपादध्यात् पशूनाम् च यजमानस्य च प्राणमिति प्राणं च आयुः च अपीति दध्यात् तस्मात् न अन्यान् उत्तरेत्युत्तरा इष्टका उपधेयेत्युपाधेय स्वयमातृन्नामिति स्वयम् आतृन्नाम् उपेति दधाति असौ वै स्वयमातृन्नेति स्वयम् आतृन्ना अमूम् एव उपेति धत्ते अश्वम् उपेति घ्रापयति प्राणमिति प्राणम् एव अस्याम् दधाति अथो इति प्राजापत्य इति प्राजापत्यः वै अश्वः प्रजापतिनेति प्रजापतिना एव अग्निं छिनुते
स्वयमातृण्येति स्वयम् आतृण्णा भवति प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत सृष्ट्यै अथो इति स्वर्गस्येति सुभागस्य लोकस्य अनुख्यात्या इत्यनुख्यात्यै एषा वै देवानाम् विक्रान्तिरिति विक्रान्तिः यत् विकर्णीति विकर्णी यत् विकर्णीमिति विकर्णीम् उपदधातीत्युपदधाति देवानाम् एव विक्रान्तिमिति विक्रान्तिम् अनोवीति क्रमते उत्तरत इत्युत्तरतः उपेति दधाति तस्मात् उत्तरत उपचार इत्युत्तरतः उपचारः अग्निः वायुमतीति वायुमती भवति समिध्या इति समिध्यै माधवायत्वा उपयामग्रेहे दोषे शुक्रायत्वापयामग्रेहे दोषे शुचायत्वा उपयामग्रेहे दोषे नभसे त्वापयामग्रेहे दोषे नभस्यायत्वा उपयामग्रेहे दोषेश त्वापयामग्रेहे दोष्योजत्वा उपयामग्रेहे दोषि सहस्र त्वापयामग्रेहे दोषि सहस्यायत्वा उपयामग्रेहे दोषि तपस त्वापयामग्रेहे दोषि तपस्यायत्वा उपयामग्रेहे दोष्यग्नः सस्पतयत्वा इन्द्राग्ने आगतज्ञसुदङ्गेर्भिर्नभोवरेण्यम् अश्यपाहदन्धियशिता उपयामग्रेहे दोषेन्द्राग्निभ्यामिन्द्राग्निभ्यां त्वेषते योनिरिन्द्राग्निभ्यां त्वा आघाय अग्निमिन्धते स्तृणन्ते बर्हिरानुषक् येषामिन्द्रो युवा सखाः उपयामग्रेहे तोऽस्यग्नेन्द्राभ्यां त्वेषते योनिरग्नेन्द्राभ्यां त्वा ओमाः सश्चर्षणे धृतो विश्वे देवास आगता दास्वाग्सो दासुषस्सुतम् उपयामग्रेहे तोऽस्य विश्वेभ्यस्त्वा देवेभ्यः येषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः विश्वे देवास आगतशृणुतामयमग्हवम् येदं बर्हिर्निषेधत उपयामग्रेहे तोऽस्य विश्वेभ्यस्त्वा देवेभ्यः येषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः इन्द्रामरुत्व इह पाहि सोम यथा सार्याते अपेपत्सुतस्य तव प्रणेहते तव शोरशर्मन्नावे वासन्ति कवयस्व यज्ञाः उपयामग्रेहे तोषेन्द्रायत्वा मरुत्वात येषते योनिरिन्द्रायत्वा मरुत्वाते मरुत्वन्तं वृषभं वा वृधानमकवारिन्दिव्यज्ञसाशमिन्द्रम् विश्वासाहमवसे नूतनायोग्रज्ञसाहोदामिहतज्ञो वेमा उपयामग्रेहे तोषेन्द्रायत्वा मरुत्वात येषते योनिरिन्द्रायत्वा मरुत्वाते उपयामग्रेहे तोऽस्य मरुता ओजसे त्वा सजोषाः इन्द्रसगणो मरुद्भ्यः सोमं व्यववृत्रः शोरविद्वान् जहि शत्रुज्ञरपमृधो नुतस्वाधा भयं कृणहे विश्वतोः नः उपयामग्रेहे तोषेन्द्रायत्वा मरुत्वात येषते योनिरिन्द्रायत्वा मरुत्वाते महां
इंद्रो नृपदाचर्षणिप्रा उदद्विबर्हा अमिनः सहोभिः अस्मद्यग्वावृधे वीर्यायोरुः पृथः सुकृतः कर्तृभद्भूत् उपयामगृहेतोऽसि महेन्द्राय त्वेषते योनिर्महेन्द्राय त्वा महा इन्द्राय ओजसा पर्जन्यो वृष्टिर्मां इव त्वमेर्वत्सस्यावृधे उपयामगृहेतोऽसि महेन्द्राय त्वेषते योनिर्महेन्द्राय त्वा कदाचन स्तरेरसिनेन्द्रसश्चसि दासुषे उपोपेन्नमघवन् भूय इन्नुते दानं देवस्य पृच्छत आदित्येभ्यस्त्वा कदाचन प्रयुज्यस्युभे निपासि जन्मने तुरेयादित्यसवानन्द इन्द्रियमातस्था अमृतं दिव्यादित्येभ्यस्त्वा यज्ञो देवानां प्रत्येते सुम्नमादित्यासो भवता मृळयन्तः आवोर्वाचेः सोमतर्वावृत्यादग्रहोश्चद्यावारिभो वित्तरासादादित्येभ्यस्त्वा निवस्वाम् आदित्यैषते सोमपेथस्तस्मिन् मत्स्वा श्रदस्मै नरो वचसे दधातनयदाशीर्दा दम्पाते वाममश्नुतः पुमान् पुत्रो जायते विन्दते वस्पथा विश्वाः रपयेधते गृहे वाममद्य सावितर्वाममुष्व दिवे दिवे वाममस्मभ्यग्सावीः वामस्य हि क्षयस्य देवभूरेरया धिया वामभाजस्यामः उपयामगृहेतोऽसि सावित्रोऽसि च नोधाश्च नो मयि देहि जिन्वायज्ञं जिन्वायज्ञपाद्यं भगाय सवित्रे त्वा उपयामगृहेतोऽसि सुशर्मासि सुप्रतिष्ठानो बृहदुक्षाय नमः विश्वेभ्यस्त्वा देवेभ्य एषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः उपयामगृहेतोऽसि बृहस्पते सुतस्य ते देवसोमा इंद इंद्रियावतः पत्न्येवतो ग्रहांरध्यासम् अहं परस्तादहमवस्ताद्यदन्तरिक्षं तदो मे पिता सा अहज्ञसूर्यमभयतो ददर्शाकं देवानां परमं गुहायत् अग्ने वाक्पत्ने सजोर्देवेन त्वष्ट्रा सोमं पिबस्वाहा प्रजापतिर्वृषासिरेतो धारेतो मयि देहि प्रजापतेस्ते वृष्णोः रेतो धसो रेतो धामशीय उपयामगृहेतोऽसि हरिरसिहार्यो जनो हरिभ्यां त्वा हर्यो अर्धानास्था सहसो मा इन्द्राय यस्ते देवसोमा श्वशनर्भक्षो योगोसनेः तस्याद इष्टयजुषस्तुतस्तोमस्य सस्तोक्थस्योपाहोत उपाहोतस्य भक्षयामि योक्षाहि केशिना हरे वृषाणा कक्ष्यप्रा अथान इन्द्रसोमपाय
శ్రీనివాసం ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तां श्रेयोमसीय आयत्सम्भूतं भूतं चित्रकेतुः प्रभानाभान् सम्भान् ज्योतिष्मादिस्तेजस्वानाथभग्यस्तपन्नभितपन्न रोचनो रोचमानः शोभनः शोभमानः कल्याणः
दृश्रमस्य केतवो विरश्मयो जनां अणो भ्राजन्तो अग्नयो यथा उपयामगृहीतोऽसि सूर्यः यत्त्वां भ्राजयेषते योनिः सूर्यः यत्त्वा भ्राजे सूर्यभ्राजस्वन् भ्राजस्वाग्नस्त्वं देवेष्वसि भ्राजस्वानहं मानुष्येषु भूयसम् उदुत्यञ्जातवेदसं देवं वाहन्ति केतवः दृशे विश्वाय सूर्यम् उपयामगृहीतोऽसि सूर्यः यत्त्वा भ्राजयेषते योनिः सूर्यः यत्त्वा भ्राजे सूर्यभ्राजस्वन् भ्राजस्वाग्नस्त्वं देवेष्वसि भ्राजस्वानहं मानुष्येषु भूयसम् चित्रं देवानामुदगादनेः कञ्चक्षुर्षु मित्रस्य वरुणस्य अग्नेः आप्राद्या वा पृथिवी अन्तरिक्षज्ञ सूर्य आत्मा जगतस्तस्तुषश्च उपयामगृहीतोऽसि सूर्यः यत्त्वा भ्राजयेषते योनिः सूर्यः यत्त्वा भ्राजे सूर्यभ्राजस्वन् भ्राजस्वाग्नस्त्वं देवेष्वसि भ्राजस्वानहं मानुष्येषु भूयसम् विना इन्द्रमृधो जहिनी च यच्छावृतं युतः यो अस्मान् अभिदा सत्यधरङ्गमयतमः उपयामगृहीतोऽसीन्द्रायत्वा विमृध येषते योनिरिन्द्रायत्वा विमृधे ॐ पूर्णाहुतिमुत्तमां जहाति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा జౌవనమురాయలకు పెట్టని కోట అతివ జౌవనమురాయలకు పెట్టని కోట పతివదన సుఖరాజ్య భారంబు నిలుప పతివదన సుఖరాజ్య భారంబు నిలుప అతివ జౌవనమురాయలకు పెట్టని కోట పతివదన సుఖరాజ్య భారంబు నిలుప పతివదన సుఖరాజ్య భారంబు నిలుప
కలికి రమణునకునే కథమొసగను అలివేణి ధమ్మిల్ల మంధకారపు భూమి కలికి రమణునకునే కథమొసగను పొలచికి బాహువులు పువ్వు దీగెల కొనలు పొలసి ప్రాణేశువల కొలల తలబెనచ పొలచికి బాహువులు